श्रीमद् रामायणे सुन्दरकाण्डे एकचत्वारिंशः सर्गः। स च वाग्भिः प्रशस्ताभिः गमिष्यन् पूजितस्तया तस्मादेशादपक्रम्य चिन्तयामास वानरः। अल्पशेषम् इदं कार्यं दृष्टेयम् असितेक्षणा त्रीनुपायानतिक्रम्य चतुर्थ इह दृश्यते। न सामरक्षसु गुणाय कल्पते न दानमर्थोपचितेषु युज्यते न भेदसाध्या बलदर्पिता जनाः पराक्रमस्त्वेव ममेह रोचते। न चास्य कार्यस्य पराक्रमादृते विनिश्चयः कच्चितिहोपपद्यते। हतप्रवीराश्चरणे हि राक्षसाः कथञ्चिदीयुर्यदिहाद्यमार्दवम्। कार्ये कर्मणि निर्दिष्टे यो बहून्यपि साधयेत् पूर्वकार्याविरोधेन स कार्यं कर्तुमर्हति। न ह्येक साधको हेतुः स्वल्पस्यापीह कर्मणः यो ह्यर्थं बहुधा वेद स समर्थोऽर्थसाधने। इहैव तावत् कृतनिश्चयो ह्यहं यदि व्रजेयं प्लवगेश्वरालयं। परात्मसम्मर्दविशेषतत्त्ववित् ततः कृतं स्यान्मम भर्तृशासनं। कथं नु कल्वद्य भवेत् सुखागतं प्रसह्य युद्धं मम राक्षसैः सह। तथैव कल्व आत्मबलं च सारवत् सम्मानयेन्मां चरणे दशाननः। ततः समासाद्य रणे दशाननं समन्त्रिवर्गं सबलप्रयायिनं। हृतिस्थितं तस्य मतं बलं च वै सुखेन मद्वाहमिदः पुनर्व्रजे। इदमस्य निशंसस्य नन्दनोपममुत्तमं वनं नेत्रमनःकान्तं नानाद्रुमलतायुतम्। इदं विध्वंसयिष्यामि शुष्कं वनमिवानलः अस्मिन् भग्ने ततः कोपं करिष्यति दशाननः। ततो महत्शाश्वमहारतद्विपं बलं समादेशति राक्षसाधिपः। त्रिशूलकालाय सपट्टसायुधं ततो महद्युद्धमिदं भविष्यति। अहं तु तैः सम्यदि चण्डविक्रमैः समेतरक्षोभिरसह्यविक्रमः। निहत्य तद् रावणचोदितं बलं सुखं गमिष्यति कपीश्वरालयं। ततो मारुतवत् क्रुद्धो मारुतिर्भीमविक्रमः ऊर्वेगेन महता द्रुमान् क्षेप्तुम् अथारभत। ततस्तु हनुमान् वीरो बभञ्ज प्रमदावनं मत्तद्विजसमागुष्टं नानाद्रुमलतायुतं। तद्वनं मदितैर्वृक्षैः भिन्नैश्च सलिलाशयैः चूर्णितैः पर्वताग्रैश्च बभूव अप्रियदर्शनं। नानाशकुन्तविरुतैः प्रभिन्नैः सलिलाशयैः ताम्रैः किसलयैः क्लान्तैः क्लान्तद्रुमलतायुतं। न बभौ तद्वनं तत्र दावानलहतं यथा व्याकुलावरणारेजुः विह्वला इव तालताः। लतागृहैश्चित्रगृहैश्च नाशितैः महोरगैर्व्यालमृगैश्च निर्धुतैः शिलागृहैरुन्मदितैस्तथा गृहैः प्रनष्टरूपं तदभून्महद्वनं। सा विह्वला शोकलता प्रताना वनस्थली शोकलता प्रताना जाता दशास्य प्रमदावनस्य कपेर्बलादिप्रमदावनस्य। ततः स कृत्वा जगदीपतेर्महान् महत्यलीकं मनसो महात्मनः। युत्सुरेखा बहुभिर्महाबलैः
श्रिया जलं स्तोरणमास्तितः कपिः इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 41 सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।